वाजीशहमान उग्रः अभिवीरो अभिषद्वासहो जाजित्रमिन्दरतमा ऋषभोभिता भद्रभिदं गोभिदं वज्रबाहुं जयन्तं निरप्रमिणं तमोजसा इमगुंसजाता अनवीरयध्वमिन्द्रगुंसखाय अनुसगुंरवध्वं मा अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमं नरेन्द्रः दृश्यवनः मृतनाखाय युधिस्माकगुंसेन अपत प्रयसो इंद्र आसान्नेता बृहस्पति दक्षिणा यज्ञः पुर एतुषो महादेवसेना नामभिभञ्जतीनाम् यन्तुरम्मा इन्द्रस्य विष्णो ब्रह्मस्य राज्य आद्यानां मरुता पुंसत उग्रम्मा महामनसां भवनजमानां गोभद्देवानां जयता मुदसात उदरखयमगमन्नायुधान सतनामा मकानां मनागुंशीर्वदहन्वाजिनां वाजिनां युधानां जयतां यन्तु भूखाः अस्माकमिन्द्रः शन्दिते कुतजेस्माकं जायितमस्तज्जयन्तु स्माकं वीरा उतरे भवन्तु स्माकं देवा अवताः भिखो अमेघं चितं प्रतिलोभयन्ति गृहाणाङ्गानपे परीः अभिप्रेः नृतहर्षोऽशोकैरं दैनामित्रास्तमसा सजं नामा अवसृष्टा परापत सर्वे ब्रह्मशकुंशिते गच्छान् मित्रान् प्रपदसमामीखाकं जनक्षितः प्रीता जयता नर इन्द्रो वः शर्म यक्षतुग्रावः शम्दु